ध्यानम्। ॐ कालाभ्याभाम् कटाक्षैररिकुलभयदाम् मौलिबद्धेन्दुरेखाम् शङ्खम् चक्रम् कृपाणम् त्रिशिखमपि करैरुद्वहन्तीम् त्रिनेत्राम् सिंहस्कन्धाधिरूढाम् त्रिभुवनमखिलम् तेजसा पूरयन्तीम् ध्यायेद्दुर्गाम् जयाख्याम् त्रिदश परिवृताम् सेविताम् सिद्धिकामैः। ॐ ऋषिरुवाच शक्रादयः सुरगणा निहतेति वीर्ये तस्मिन् दुरात्मनि सुरारिबले च देव्या ताम् तुष्टुवः प्रणति नम्रशिरोधराम् सा वाग्भिः प्रहर्ष पुलकोद्गमचारुदेहाः देव्या यया ततमिदम् जगदात्मशक्त्या निःशेषदेवगणशक्तिसमूहमूर्त्या तामम्बिकामखिलदेवमहर्षिपूज्याम् भक्त्या नतास्मभि दधातु शुभानि सा नः। यस्याः प्रभावमतुलम् भगवाननन्तः ब्रह्माहरश्च न हि वक्तुमलम् बलम् च सा चण्डिकाखिलजगत्परिपालनाय नाशाय ताशुभभयस्य मतिम् करोतु। या श्रीस्वयम् सुकृतिनाम् भवनेष्वलक्ष्मीः पापात्मनाम् कृतधियाम् हृदयेषु बुद्धिः श्रद्धा सताम् कुलजनप्रभवस्य लज्जा ताम् त्वाम् नतास्म परिपालय देवि विश्वम्। किम् वर्णयाम तव रूपमचिन्त्यमेतत् किम् चातिवीर्यमसुरक्षयकारि भूरि किम् चाहवेषु चरितानि तवाद्भुतानि सर्वेषु देव्यसुरदेवगणादिकेषु हेतुः समस्तजगताम् त्रिगुणापि दोषैः न ज्ञायते हरिहरादिभिरप्यपारा सर्वाश्रयाखिलमिदम् जगदंशभूतम् अव्याकृता हि परमा प्रकृतिस्त्वमाद्या। यस्याः समस्तसुरता समुदीरणेन तृप्तिम् प्रयाति सकलेषु मखेषु देवी स्वाहासि वै पितृगणस्य च तृप्तिहेतुः उच्चार्यसे त्वमत एव जनैः स्वधा च या मुक्तिहेतुरविचिन्त्य महाव्रता त्वम् अभ्यस्यते सुनियतेन्द्रियतत्त्वसारैः मोक्षार्थिभिर्मुनिभिरस्तसमस्तदोषैः विद्याधिसा भगवती परमा हि देवी शब्दात्मिका सुविमलर्घ्यजुषाम् निधानम् उद्गीतरम्यपदपाठवताम् च साम्नाम् देवी त्रयी भगवती भवभावनाय वार्ता च सर्वजगताम् परमार्तिहन्त्री मेधासि देवि विदिताखिलशास्त्रसारा दुर्गादिदुर्गभवसागरनौरसङ्गा श्रीः कैटभारिहृदयैककृताधिवासा गौरी त्वमेव शशिमौलिकृतप्रतिष्ठा ईषत्सहासममलम् परिपूर्णचन्द्र बिम्बानुकारिकनकोत्तमकान्तिकान्तम् अत्यद्भुतम् प्रहृतमात्तरुषा तथापि वक्त्रम् विलोक्य सहसा महिषासुरेण दृष्ट्वा तु देवि कुपितम् भ्रुकुटीकरालम् उद्यच्छशाङ्कसदृशच्छवियन्न सद्यः प्राणान्मुमोच महिषस्तदतीव चित्रम् कैर्जीव्यते हि कुपितान्तकदर्शनेन देवि प्रसीद परमा भवती भवाय सद्यो विनाशयसि कोपवती कुलानि विज्ञातमेतदधुनैव यदस्तमेतत् नीतम् बलम् सुविपुलम् महिषासुरस्य ते सम्मता जनपदेषु धनानि तेषाम् यशाम् स न च सीदति धर्मवर्गः धन्यास्त एव निवृतात्मजभृत्यदारा येषाम् सदाभ्युदयदा भवती प्रसन्ना धर्म्याणि देवि सकलानि सदैव कर्माणि अत्यादृतः प्रतिदिनम् सुकृतीकरोति स्वर्गम् प्रयाति च ततो भवती प्रसादात् लोकत्रये विफलदा ननु देवि तेन दुर्गे स्मृता हरसि भीतिमशेषजन्तोः स्वस्थैः स्मृतामतिमतीव शुभाम् ददासि दारिद्र्यदुःखभयहारिणिका त्वदन्या सर्वोपकारकरणाय सदार्द्रचित्ता एभिर्हतैर्जगदुपैति सुखम् तथैते कुर्वन्तु नाम नरकाय चिराय पापम् सङ्ग्राममृत्युमधिगम्य दिवम् प्रयान्तु
मत्वेति नूनमहितान् विनिहंसि देवी दृष्ट्वैव किम् न भवती प्रकरोति भस्म सर्वासुरानरिषु यत्त्वहिनोषि शस्त्रम् लोकान् प्रयान्तु रिपवोऽपि हि शस्त्रपूता इत्थम् मतिर्भवति तेष्वपितेति साध्वी खड्गप्रभानिकरविस्फुरणैस्तथोग्रैः शूलाग्रकान्तिनिवहेन ऋषोऽसुराणाम् यन्नागता विलयमंशुमदिन्दुखण्डयोऽज्ञाननम् तव विलोकयताम् तदेतत् दुर्वृत्तवृत्तशमनम् तव देवि शीलम् रूपम् तथैतदविचिन्त्यमतुल्यमन्यैः वीर्यम् च हन्तृहृतदेव पराक्रमाणाम् वैरिष्वपि प्रकटितैव दया त्वयेत्थम् केनोपमा भवतु तेऽस्य पराक्रमस्य रूपम् च शत्रुभयकार्यतिहारि कुत्र चित्ते कृपा समरनिष्ठुरता च दृष्टा त्वय्येव देवि वरदे भुवनत्रयेऽपि त्रैलोक्यमेतदखिलम् रिपुनाशनेन त्रातम् त्वया समरमूर्धनितेऽपि हत्वा नीतादिवम् रिपुगणाभयमप्यपास्तम् अस्माकमुन्मदसुरारिभवम् नमस्ते शूलेन पाहि नो देवि पाहि खड्गेन चाम्बिके दण्डास्वनेन नः पाहि चापज्यानि स्वनेन च प्राच्याम् रक्ष प्रतीच्याम् च चण्डिके रक्ष दक्षिणे ब्राह्मणेनात्मशूलस्य उत्तरस्याम् तथेश्वरि सौम्यानि यानि रूपाणि त्रैलोक्ये विचरन्ति ते यानि चात्यर्थघोराणि ते रक्षास्मांस्तथा भुवम् खड्गशूलगदादीनि यानि चास्त्राणि तेऽम्बिके करपल्लवसङ्गीनि तैरस्मान् रक्ष सर्वतः ऋषिरुवाच एवम् स्तुतासुरैर्दिव्यैः कुसुमैर्नन्दनोद्भवैः अर्चिता जगताम् धात्री तथा गन्धानुलेपनैः भक्त्या समस्तैस्त्रिदशैर्दिव्यैर्धूपैस्तु धूपिता प्राह प्रसादसुमुखी समस्तान् प्रणतान् सुरान् देव्युवाच प्रियताम् त्रिदशाः सर्वे यदस्मत्तोऽभिवाञ्छितम् देवा ऊचुः भगवत्या कृतम् सर्वम् न किञ्चिदवशिष्यते यदयम् निहतः शत्रुरस्माकम् महिषासुरः यदि चापि परो देयस्त्वयास्माकम् महेश्वरी संस्मृता संस्मृता त्वम् नो हिंसेथाः परमापदः यश्च मर्त्यस्तवैरेभिस्त्वाम् स्तोष्यत्यमलानने तस्य वित्कर्ति विभवैर्धनदारादिसम्पदाम् वृद्धयेऽस्मत्प्रसन्ना त्वम् भवेथाः सर्वदाम्बिके ऋषिरुवाच इति प्रसादिता देवैर्जगतोऽर्थे तथात्मनः तथेत्युक्त्वा भद्रकाली बभूवान्तर्हिता नृप इत्येतत्कथितम् भूपसम्भूता सा यथा पुरा देवी देवशरीरेभ्यो जगत्त्रयहितैषिणी पुनश्च गौरी देहात् सा समुद्भूता यथा भवत् वधाय दुष्टदैत्यानाम् तथा शुम्भनिशुम्भयोः रक्षणाय च लोकानाम् देवानामुपकारिणी तच्छृणुष्व मया ख्यातम् यथावत् कथयामि ते ह्रीम् ओम् इति श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवीमाहात्म्ये शक्रादिस्तुतिर्नाम चतुर्थोऽध्यायः।